यह कार्यक्रमः केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रतिष्ठितेन भोपाल परिसरेण समायोजितः वर्तते। कमपि सामयिकं प्रधानभूतं महत्वपूर्णं विषयं यतोहि भारतीया शिक्षा अधुना कस्मिंश्चित् संक्रमण काले वर्तते। अस्मिन् कार्यक्रमे सह वक्तारः आचार्य मदन मोहन झा महोदयाः अपि सन्ति। यद्यपि ते न प्रविष्टवन्तः सन्ति इति भावयामि, तथापि अहं तेषां हार्दम् अभिनन्दनं स्वागतं च करोमि। पुनश्च कार्यक्रमस्य ये वस्तुतः संरक्षकः एवं मार्गदर्शकः प्रधानभूतः परिसरस्य निदेशकाः अस्माकम् अभिन्नहृदयाः आचार्य प्रकाश चंद्र पांडे वर्याः, तेषामपि अहम् अभिनन्दनं करोमि। पुनश्च संचालकाः मम शिष्याः डॉक्टर अरूप कुमार पांडेयः एवं शिष्यकल्पाः आचार्य नियोजकत्वेन अयं कार्यक्रमः प्रवर्तते। अन्ये च बहवः अस्माकं विश्वविद्यालयस्य स्वस्वपरिसरेषु कार्यं कुर्वाणः आचार्यः, अन्ये सर्वेपि प्राध्यापकाः एवं हर्षः भवति यत् बहवः अस्माकं छात्राध्यापकाः छात्राध्यापिकाः अपि अस्मिन् कार्यक्रमे समवेताः वर्तन्ते। बहुशः वस्तुतः तेषां कृते अपि केचन परामर्शः प्रदत्तः वर्तन्ते। ऑनलाइन युगं वर्तते, अतः ऑनलाइन प्रोटोकॉल यत् भवति मर्यादा पालनीया सर्वैः। अतः यत् परामृश्यते आचार्यैः क्वचित् म्यूट् कर्तुं, क्वचित् वीडियो स्टाप् कर्तुम् इत्यादिकम्, एतदपि सर्वं शिक्षानीतेः एव अङ्गभूतं वर्तते। नो चेत् शिक्षायाः प्रापणे एवम् उद्देश्यानां पूर्तौ क्वचित् अपि लघुः अपि अवरोधः भवति चेत् लक्ष्यं पूरितं न भवति। तथापि सर्वेपि अभिनन्दनार्हः श्रोतारः श्रोत्र्यश्च। वस्तुतः अनूप कुमार पाण्ड्यस्य संबोधनं श्रुत्वा सर्वप्रथमं मनसि आगतं, यतोहि संस्कृत शिक्षायां राष्ट्रीय शिक्षा नीतेः क्रियान्वयनम् इत्युक्ते यत्किमपि वर्तमानं वर्तते तत् स्थाने अस्माभिः कश्चन परिष्कारः करणीयः। परन्तु या प्रवृत्तिः या स्वभावः यत् आत्मगतं भवति, वर्तमानं वा प्राक्तनं वा तस्य दूरीकरणे ममापि विलम्बस्तु जायते एव प्रयासः करणीयः भवति। चतुर्भ्यः मासेभ्यः वयं केन्द्रीय संस्कृत विश्वविद्यालयत्वेन स्मः, परन्तु ममापि स्खलनम् अधुनापि राष्ट्रीय संस्कृत संस्थानस्य अध्यापकाः, संस्थानस्य परिसरः इति अहम् एकं केवलं दृष्टान्तं स्वीकृतवान्। यतोहि या कापि नीतिः अथवा यः कापि परामर्शः संस्कारः भवति तथा आत्मबोधः भवति यत् त्यागेपि कदाचित् अवधानतया नवधानतया वा कष्टम् अनुभूयते अस्माभिः, तथा अस्माकम् आत्मसंस्कृतिः लक्ष्यते। भवतु नाम केवलम् अहं भवद्भिः सह किञ्चित् धारां किञ्चित् योजयामि इति विचिन्त्य एतद् वाक्यं उक्तवान्। राष्ट्रीय शिक्षा नीति 2020 वर्षे या आगता वर्तते। वयं बहु चर्चां कुर्वन्तः स्मः तस्मिन् विषये। कदाचित् अधुनापि कश्चन परिष्कारः भवितुम् अर्हति इति अहं भावयामि। अत एव सर्वत्र
अस्मिन् विषये चर्चाः जायमानाः सन्ति, चर्चा स्वयमेव भवितुमर्हति। एकं कारणं नीतौ किं वर्तते अन्तिमरूपेण तत् सर्वैः अवगन्तव्यं। पुनश्च द्वितीयं यत् चर्चायां यदि कश्चन एतादृशः परिष्कारः अपेक्षितः स्यात् यत् शिक्षानीतेः लक्ष्यं पूरयितुं योग्यः स्यात्, उचितः स्यात्, उत्तमः स्यात्, पुनः कदाचित् तस्य संयोजनं कर्तुं शक्यते। यतः अधुनापि शिक्षायाः पाठ्यचर्या रूपरेखा न निर्मिता अस्ति एवं अध्यापक शिक्षायाः कृते अपि पाठ्यचर्यायाः रूपरेखा अधुना गर्भे एव वर्तते, भविष्यति नूनम्। अतः चर्चा काले अहं यत् अनुभवामि, भवन्तः यत् अनुभवन्ति तत्सर्वं यदि नवनीतरूपेण आगच्छति चेत् सर्वेषां लाभाय भविष्यति इति चिन्तयामि। मया वस्तुतः चिन्तितम् आसीत् किञ्चित् या संस्कृत शिक्षा अधुना वर्तते एवं संस्कृत शिक्षा यां यदा राष्ट्रीय शिक्षानीतेः प्रवेशः भविष्यति तदानीं किं स्वरूपं भविष्यति तत् विचिन्त्य किञ्चित् अहं चर्चां करिष्यामि। परन्तु अहम् अनुभवामि राष्ट्रीय शिक्षानीतिः वस्तुतः वदति किं, शिक्षा कीदृशी भवेदिति, तत्र किं किं समाहितं स्यात्, तां शिक्षां प्रदातुं कीदृशः अध्यापकः अपेक्षितः वर्तन्ते, अध्यापकानां कीदृशं प्रशिक्षणम्, अनन्तरं तेषाम् अध्यापकानां प्रशिक्षणाय कीदृशी अध्यापकशिक्षा भवेदिति अस्माभिः चिन्तनीयं। परन्तु अहं चिन्तयामि यतोहि प्रातः आरभ्य अहम् अवलोकयामि यदा वयं शिक्षानीतौ किं लिखितं वर्तते तान् अंशान् वयं स्वीकुर्मः तर्हि अस्माकं यैः एषा नीतिः सम्यक् न पठिता वर्तते छात्रैः छात्राभिः तेषामपि किञ्चित् ज्ञानं स्यात्। PDF PPT अहं किञ्चित् सज्जीकृतवान् नास्मि, तत्र मम प्रवेशः अपि तथा अधुना वर्तते। अतः यत् अपेक्षितः वर्तते राष्ट्रीय शिक्षानीतौ यत् लिखितं वर्तते तम् अहम् उद्धरिष्यामि। भवन्तः सर्वे शिक्षाशास्त्रिणः जानन्ति एव, शिक्षा नाम त्रिध्रुवीया सर आप म्यूट है, आवाज नहीं आ रही आपकी। अस्तु, भवान् सूचयतु यदा एतत् अधुना आगच्छति। जी जी सर आगच्छति। शिक्षा नाम त्रिध्रुवीय प्रक्रिया इति वयं पठितवन्तः। त्रिमुखत्वम् एतस्याः शिक्षायाः वर्तते इति सर्वैः ज्ञायते एव। तानि त्रीणि मुखानि कानि अथवा ध्रुवानि कानि, शिक्षा छात्रः केन्द्रीभूतः वर्तते, शिक्षकः वर्तते एवं पाठ्यक्रमः अस्ति। शिक्षक छात्रयोः मध्ये या शिक्षण प्रक्रिया प्रवर्तते तत्र कस्य वस्तु पाठ्यक्रमः स्यात् यस्य संप्रेषणं शिक्षकेन स्वानुभवेन छात्राणां समक्षं क्रियते। किं लक्ष्यं स्वीकृत्य पाठ्यक्रमः निश्चितः भवति। अतः तानि लक्ष्यानि कानि स्युः, तेन पाठ्यक्रमेण किं प्राप्तं स्यात् इति सर्वं यत् व्यापकं स्वरूपं वर्तते सा भवति पाठ्यचर्या। पाठ्यचर्यायाः आधारः भवति काचन शिक्षानीतिः कस्यापि समाजस्य, कस्यापि देशस्य, कस्यापि राष्ट्रस्य। वयं जानीमः द्रुतगत्या परिवर्तनानि अधुना समग्रेऽपि विश्वे जायमानानि सन्ति। अतः काले काले तस्यां नीतौ किंचित परिष्कर्तुं किंचित योजयितुम् आवश्यकता भवति। वयं सर्वे जानीमः शिक्षायाः त्रीणि प्रमुखानि यानि कार्याणि शिक्षाविद्भिः उच्यन्ते। तत्र प्रथमं तु एतदेव वर्तते, अस्माकं या संस्कृतिः वर्तते तस्याः संस्कृतेः संरक्षणं कुर्यात् शिक्षा। अनन्तरं संरक्षितां संस्कृतिं अन्यस्याः सन्तत्याः कृते
संप्रेषयेत शिक्षा या भाविनी संतति अस्माकं वर्तते। तृतीयं च प्रधानभूतं कार्यं भवति यत् तस्यां युगानुरोधेन कालानुरोधेन यत्र कुत्रापि परिष्कारः अपेक्षितश्चेत् यदि यत्र जलं बहुकालपर्यन्तं स्थितं भवति तत्र कश्चन परिष्कारः अपेक्षितः भवत्येव। अतः शिक्षा तत्र परिष्कारम् अपि करोति। अतः समये समये यः परिष्कारः अपेक्षितः वर्तते तं परिष्कारं यदि अवलोकयामः तर्हि स्वतन्त्रे भारते एषा खलु नीति तृतीयवारम् अस्माकं समक्षं नूतनरूपेण आगच्छति। कः प्रमुखः परिष्कारः कः अस्ति? तस्मिन् परिष्कारे वयं ये विशिष्य संस्कृत शिक्षया संयुताः भवामः, संस्कृता या शिक्षा वर्तते तां शिक्षां प्रवर्तयामः अनुवर्तयामः, तेषां कृते किं महत्वपूर्णं वर्तते। तर्हि यदि अहं तिसृणामपि शिक्षाणाम् अवलोकनं करोमि तर्हि अस्मिन् पर्याये या शिक्षा नीति मया अवलोकिता यदि संख्यात्मकदृष्ट्या अवलोकयामश्चेत् बहुत्र प्रथमवारं मन्ये संस्कृत शब्दस्य बहुत्र प्रयोगः मया अवलोकितः। भारतीय संस्कृति पदस्य बहुत्र प्रयोगः अवलोकितः। भारतीय परंपरा, भारतीय ज्ञानम् इति पुनश्च यः स्वप्नः एतस्य विजन एतस्य वर्तते यदि तद् वयम् अवलोकयामः तर्हि प्रायः तत्र लिखितं वर्तते विजन मध्ये यत् भारतीय परंपरा एवं भारतीय मूल्यानि यत्र भवन्ति तान् आधारीकृत्य या शिक्षा अस्माभिः निर्मिता भवेत् सा एव अस्माकम् अभीष्टा इति प्रायेण विजन मध्ये अवलोकितमस्ति। अहं पठामि। इस राष्ट्रीय शिक्षा का विजन भारतीय मूल्यों से विकसित शिक्षा प्रणाली है जो सभी को उच्चतर गुणवत्ता शिक्षा उपलब्ध कराके और भारत को वैश्विक ज्ञान महाशक्ति बनाकर भारत को एक जीवंत और न्याय संगत ज्ञान समाज में बदलने के लिए प्रत्यक्ष रूप से योगदान करेगी। पूर्व प्राक्तन नीतयः अपि सर्वेषु आयामेषु सर्वत्र दृष्टिपातं कृतवन्तः, परन्तु भारतं पुनः जगद्गुरुः इति विरुदेन विभूषितः भवेत् इति धिया इति दृष्ट्या च एषः यः स्वप्नः वर्तते सः स्वप्नः प्रथमवारं स्पष्ट शब्दैः अस्माभिः अवलक्ष्यते। चिन्तयन्तु, यदि त्रिध्रुवीय शिक्षा वर्तते छात्रस्य अपि तत्र चर्चा स्यात् नीतौ, शिक्षकस्यापि स्यात्, पाठ्यचर्यायाः अवश्यं चर्चा स्यात्। अस्यां शिक्षा नीतौ राष्ट्रीय शिक्षा नीतेः परिचयं प्रदाय छात्रस्य अवस्थानुगुणं छात्रस्य विविध स्टेज इति अनुसारं तानि उद्देश्यानि स्युः तेन पठनीयम् इति चर्चा अत्र वर्तते। पुनश्च शिक्षकस्य विषये तु प्रायः अहं मन्ये त्रिषु स्थानेषु अथवा त्रिषु वर्गेषु चर्चा वर्तते। शिक्षक शिक्षायाः दृष्टिकोणं, शिक्षकानां पदस्थापनं, शिक्षकानां योग्यता, शिक्षकेभ्यः अपेक्षा एवं अनन्तरं पुनः अध्यापक शिक्षा कीदृशी भवेत्। पुनश्च कश्चन एकः विशिष्टः बिन्दुः यः वर्तते सः बिन्दुः संस्कृत शिक्षां, संस्कृत विश्वविद्यालयानां शिक्षां, संस्कृत छात्रस्य और संस्कृत शिक्षायां के पाठ्यक्रमाः स्युः एवं ते पाठ्यक्रमाः तानि उद्दिश्यानि च सामान्य रूपेण शिक्षा वर्तते
एवं राष्ट्रीय विकासे च तस्याः शिक्षायाः किं योगदानं वर्तते इति बहु चर्चितं वर्तते प्रथमवारम् इति अस्माकं कृते हर्षस्य विषयः वर्तते। किञ्चित् अवलोकयामः, परिचयात् प्रारम्भं कुर्मः, अनन्तरं प्रतिबिन्दु संक्षेपरूपेण वयम् आगच्छामः, ये अनन्तरम् अस्माभिः कीदृशी पाठ्यचर्या रूपरेखा निर्मातव्या, यत् निर्मिता न वर्तते यावत् अस्माकं रूपरेखा न आगमिष्यति तावत् कालपर्यन्तं वयं राष्ट्रीयशिक्षानीतेः क्रियान्वयनं स्वयं संस्थादृष्ट्या कर्तुं समर्थाः न भविष्यामः एवं सर्वे जानन्ति। शिक्षा पूर्ण मानव क्षमता को प्राप्त करने, एक न्याय संगत और न्यायपूर्ण समाज के विकास और राष्ट्रीय विकास को बढ़ावा देने के लिए मूलभूत आवश्यकता है। स्मरन्तु, शिक्षायाः द्विविधानि उद्देश्यानि कल्पितानि सन्ति। एकं वैयक्तिकम् उद्देश्यम्, एकं भवति सामाजिकम् उद्देश्यम्। अत्र एकस्मिन्नेव वाक्ये प्रारम्भे एव शिक्षानीतौ द्वयोः अपि उद्देश्ययोः समानरूपेण अत्र अवस्थितिः वर्तते। पूर्ण मानव क्षमता का की प्राप्ति, इसका वैयक्तिकम् उद्देश्यं वर्तते। पुनश्च न्याय संगतः समाजः एवं न्यायपूर्णः समाजः स्यात्, एतदर्थं शिक्षा इति सामाजिकम् उद्देश्यम् अपि अत्र। गुणवत्तापूर्ण शिक्षा अवधि, गुणवत्तापूर्णा शिक्षा एषा सर्वैः प्राप्तव्या। तर्हि यतोहि समग्रे विश्वे यदि सामाजिक न्यायः, समरसता च वैज्ञानिकी उन्नतिश्च अस्माभिः प्राप्तव्या, तर्हि तस्याः एकैव कुञ्चिका वर्तते, यत् शिक्षा गुणवत्तापूर्णा स्यात्। गुणवत्तापूर्ण शब्दस्य समग्र शिक्षानीतौ बहुवारं चर्चा कृता वर्तते। मन्ये एषः कश्चन विशिष्टः परिष्कारः वर्तते। वयम् अनुभूतवन्तः शिक्षायां क्वचित् गुणवत्तायाः ह्रासः जातः अस्ति अथवा नास्ति। गुणवत्ता इति पदेन किं स्वीकरणीयं? यदि वयं वदामश्चेत् गुणः नाम गुणेनैव तस्य मूल्यं निर्धारितं भवति। शिक्षायाः कीदृशी शिक्षा, कियती मूल्यवती शिक्षा, अतः मूल्यम् आश्रित्य या शिक्षा प्रदीयते सैव शिक्षा गुणवत्तापूर्णा भवति, मूल्याधारिता भवति। अतः गुणः नाम मूल्यं, तस्याः एव शिक्षायाः समाजे राष्ट्रे च मूल्यं। मूल्यम् इत्युक्ते सैव शिक्षा विकासे प्रगतौ च योगदानं कर्तुं शक्नोति, यस्याः शिक्षायाः स्वयमपि किमपि मूल्यं स्यात्। तत् मूल्यं कथम् आधापितं स्यात् इति गुणाः तत्र केचन आगच्छेयुः। अत्रैव अहं किञ्चित् वक्तुम् इच्छामि। यदि शिक्षायां गुणः देयः, येन छात्राः गुणवत्तापूर्णां शिक्षां स्वीकुर्युः, तर्हि अध्यापक शिक्षा गुणपूर्णा स्यात्। एवं अस्माकम् अध्यापकाः अपि तैः गुणैः युक्ताः स्युः। यः यत् न दृष्टवान्, यत्र न गतवान्, यत् न अनुभूतवान्, सः अन्यस्य कृते अपि तत् अनुभवयितुं, दर्शयितुं न प्रभवति इति वयं सर्वे जानीमः। अतः एषा या शिक्षा नीतिः वर्तते, तस्याः शिक्षायाः गुणान् मूल्यानि च आश्रित्य काचन रूपरेखा निर्मिता भविष्यति। पाठ्यचर्यायाः पूर्तेः कृते अध्यापक शिक्षायाः निर्माणं भविष्यति। एवं तस्याः अध्यापक शिक्षायाः प्रदानं कर्तुं न केवलम् अध्यापकाः ये निर्मीयमानाः वर्तन्ते, पुनश्च शिक्षक प्रशिक्षकाः अपि ये वर्तन्ते, तेषामपि ते एव गुणाः, सैव गुणवत्ताः तत्र स्यादिति। पुनश्च द्वितीयः बिन्दुः, यः बिन्दुः मध्याह्नकाले आचार्यैः सलूजा महोदयैः स्पृष्टः आसीत्, यत् न केवलम् आजीविकायाः कृते
अपितु वैश्विक पारिस्थितिक्याम् अपि तीव्रगत्या यानि परिवर्तनानि जायमानानि वर्तन्ते तेन किं कः परिष्कारः शिक्षायां करणीयः वर्तते। किमर्थं तृतीयवारं शिक्षानीतिः प्रायः 68 मध्ये प्रथमा, 86 मध्ये द्वितीया, अधुना 20-सहस्रतमे वर्षे तृतीया आगता, पुनः 10 वर्षेषु वा 15 वर्षेषु यतोहि यत् वृत्तेः साधनानि वृत्तेः ये क्षेत्राणि वर्तन्ते तत्रापि द्रुतं परिवर्तनम् एषम् एवं वैश्विक या इकोलॉजिकल सिस्टम पारिस्थितिकी वर्तते तत्रापि यदि द्रुतगत्या किंचित् परिवर्तनं जायमानं वर्तते तर्हि 20 वर्षेभ्यः पूर्वं मादृशाः ये प्राध्यापकाः ये शिक्षां प्राप्तवन्तः सन्ति ये यदि ऑनलाइन माध्यमेन अधुना शिक्षणीयं चेत् तस्य ज्ञानं न प्राप्स्यन्ति तर्हि अस्यां परिस्थितौ ते प्रासंगिकः न भवेयुः इत्यर्थं किं किम् अपेक्षितं पुनः पुनः तदेव तत्र लिखितं वर्तते। यत् शिक्ष्यते तत् तु शिक्षन्तामेव छात्राः, परन्तु अध्यापकस्य कर्म वर्तते सततं छात्राः शिक्षमाणाः एव तिष्ठन्तु सर्वदा आजीवनं, तादृशी प्रवृत्तिः तेषु छात्रेषु स्यात्। नो चेत् किं भवति, प्रायः भवन्तः सर्वे जानन्ति समस्या एषः वर्तते। साक्षात्कारेषु वयं बहुत्र गच्छामः, एवं यस्मिन् विषये कश्चन आगतः वर्तते किञ्चित् साक्षात्कारं प्रदातुं यस्मिन् विषये पृच्छ्यते चेत् कदाचित् एतत् उत्तरम् आगच्छति 20 वर्षेभ्यः प्राक् अस्माभिः एषः विषयः पठितः महोदयः अधुना न स्मर्यते। यतोहि सततं शिक्षणस्य अधिगमस्य या प्रवृत्तिः वर्तते सा प्रवृत्तिः नास्ति, युगं परिवर्तितं वर्तते। चिकित्सकं पश्यतु, किमपि न्यायविदं पश्यतु, अन्य व्यवसायरत व्यक्तिं पश्यतु, सः कदापि वक्तुं न शक्नोति यत् अहं तु 20 अथवा 30 वर्षपूर्वं यथा पठितवान् आसं, यानि उपकरणानि आसं तानि एव जानामि, अन्यानि न जानामि यत् सः अप्रासंगिकः भविष्यति, असामयिकः भविष्यति, कोऽपि ततः चिकित्सां कर्तुं न गमिष्यति। यतोहि तेन तस्य लाभः भवितुं नार्हति, एवं कियन्तः रोगाः अधुना वर्धिताः वर्तन्ते। तथैव शिक्षाक्षेत्रमपि वर्तते। शिक्षायां प्रतिपदं विषयाः नूतनाः आगच्छन्ति, वृत्तयः नूतनाः आगच्छन्ति, तदर्थं कर्तुम् अधुना सज्जता। एतत् सर्वम् अस्माभिः संस्कृतशिक्षकशिक्षायां कथं चिन्तनीयं, कथं परिष्कारः अस्माकं संस्कृतशिक्षकशिक्षायां स्युः, एतत् सर्वमपि अस्माभिः चिन्तनीयं स्यादेव। पुनश्च एकत्र शिक्षानीतिः किमपि वदति, अस्माभिः यदा राष्ट्रीयशिक्षानीतेः अमुं बिन्दुं स्वीकृत्य स्वीया स्वरूपरेखा पाठ्यक्रमो निर्मातव्या, अवश्यम् एतस्य योजनं तत्र करणीयमेव। किं लिखितं वर्तते, यतोहि शिक्षायां विषयवस्तु वयं किं कुर्मः, नूतनं किमपि ज्ञानम् आगतं चेत् एकं नूतनं पत्रम् अस्माभिः कल्पितं भवति। वयं 5 वर्षेभ्यः प्राक् यां रूपरेखां स्वीकृत्य पाठ्यक्रमं रचितवन्तः, यः पाठ्यक्रमः अधुनापि अनुवर्तमानः वर्तते, तत्र वयं यदि अवलोकयामः, समावेशी शिक्षा नूतन संप्रत्ययः आगतः, अस्माभिः समग्रम् एकं पत्रं तत्र कल्पितं, विषयवस्तु वर्तितं। जेंडर इश्यूज आगतं चेत् स्वतन्त्रः एकः विषयः पत्रत्वेन अस्माभिः कल्पितः, पर्यावरणदृष्ट्या किमपि पत्रं कल्पितम्। एवं यः कःपि विषयः आगच्छति, केवलं विषयवस्तुवर्धनं तु भवति, परन्तु किं प्रशिक्षणे विषयवस्तुनः वर्धनं केवलम् एकेडेमिक् दृष्ट्या स्यात् अथवा किमपि आर्ट ऑफ लर्निंग। यतोहि प्रायः मया उच्यते शिक्षकस्य त्रिविधं कार्यं भवति, यदा सा किमपि शिक्षादृष्ट्या उद्देश्यानि प्रापयितुम् इच्छति। त्रिविधानि उद्देश्यानि भवन्ति तत्र शिक्षायां, यत्र भवन्तः चिन्तयन्तु,
किञ्चित् उक्तमपि अस्ति आङ्ग्ले एव, something is to be taught. किमपि एतत् भवति यत् वस्तुतः सम्प्रेषयितुं पाठनीयमेव भवति। अध्यापकः वदति, एवं छात्राः शृण्वन्ति, एवं चर्चां कुर्वन्ति, एवं किञ्चित् तद् विषये चिन्तनं कृत्वा तेषां कश्चन अधिगमः जायते। तर्हि तद् वस्तु उद्देश्यं भवति अध्यापनीयं, परन्तु something is to be lived. बहवः विषयाः भवन्ति, पाठनीयाः न भवन्ति, जीवनीयाः भवन्ति। मूल्यानि यदि कानिचन पाठ्यन्ते, एकं विशिष्टं पत्रम् अस्माभिः गुणवत्ता का भवति इति भवन्तः पठन्तु, तर्हि यूनिट् त्रयम् आगच्छति अस्माकम्। अनेन महोदयेन किम् उक्तं, प्राच्य दृष्ट्या गुणवत्ता नाम का, पाश्चात्य दृष्ट्या गुणवत्ता नाम का इति सर्वं पठित्वा किं गुणः आधातुं शक्यते वा अस्माकं छात्रस्य? न। सः तु कश्चन आदर्शः व्यक्तित्वे न भवति चेत्, अध्यापकस्य आदर्शे न भवति चेत्, अनुकरणं न क्रियते चेत् छात्रे ते गुणाः तत्र आधापितः न भवन्ति। अतः बहूनि उद्देश्यानि तथा भवन्ति यानि छात्रेण जीवनीयानि। जीवनीयानि इत्युक्ते अध्यापके अपि भवेत्, छात्रे अपि भवेत्, परिलक्षितं स्यात्। अन्येन किम् उच्चितं, महात्मा गान्धिना किम् उक्तं, टैगोर महोदयेन किम् उक्तम्, एतत् सर्वम् उक्त्वा मयि न सन्ति चेत् छात्राः गृह्णन्ति। युधिष्ठिरस्य यतः दृष्टान्तः वर्तते, सः दृष्टान्तः अस्माभिः अवलोकनीयः भवेत्। अतः something is to be taught, something is to be lived, and something is to be imitated, followed. वयम् अनुयायिनः वदामः, अस्माकं शास्त्रीय परम्परायां गुरोः एतदेव महत्त्वं भवति यत् गुरुः वस्तुतः अनुकरणीयः भवति, एवं गुरुः यत् करोति, यथा यम् आदर्शं प्रस्तौति तद् अत्यैव अस्माकं सम्प्रदायस्य काचन चर्चा तत्र चलिता। गोत्रं किमपि अस्माभिः स्वीक्रियते, ऋषयः केचन भवन्ति, तां परम्परां यदि अवलोकयामः तत्र विशिष्टम् एतदेव वर्तते यत् वयं कमपि आदर्शविशेषं, व्यक्तित्वविशेषं स्वीकृत्य अनुयायिनः भवामः, अनुयामः। अतः यदा संस्कृतशिक्षकशिक्षायाः चर्चा क्रियते तत्र एतत् त्रयं समाहितं स्यात्। अतः एव एतदेव अन्तरं वर्तते पाठ्यचर्यायाः अपि एवं पाठ्यक्रमस्यापि। प्रायः पाठ्यक्रमे किम् अध्यापनीयम् एतदेव आगच्छति, एवं किञ्चित् प्रैक्टिकल् वर्क तत्र आगच्छति, परन्तु हाउ टू लिव दोस् एम्स् and how to imitate and how to follow those aims, तस्य कृते एव पाठ्यचर्यायाः काचन रूपरेखाः अस्माकं समक्षम् आगच्छति। एतदेव उच्यते, शिक्षकः अध्यापकः भवति, पथप्रदर्शकः भवति, फैसिलिटेटर भवति इति बहु उच्यते अधुना आधुनिक समये, परन्तु सः भूमिका निर्वाहकः। छात्रेण अग्रिम जीवने राष्ट्रस्य समाजस्य अभ्युदयाय या भूमिका स्वीकरणीया वर्तते, तां भूमिकां यदि अध्यापकः स्वयं न निर्वहति, छात्राः कदापि निर्वोढुं न शक्नुवन्ति। एतदेव तृतीयस्य उद्देश्यस्य चर्चा वर्तते, अथवा तस्य मन्त्रः वर्तते, समथिंग इज टू बी इमिटेटेड अथवा अनुकरणीयं वर्तते। येन स्वयं साक्षात् कृतं किमपि न स्यात्, सः अन्यस्य कृते स्वरूपं, रूपं, आकारं वा प्रदातुं न शक्नोति। अतः शिक्षा नीतिः लिखति, शिक्षकस्य कृते प्रथमे एव वाक्ये शिक्षकः छात्रस्य भावी जीवनाय आकारं प्रददाति। भावी जीवनस्य रूपं कीदृशं स्यात् तस्य छात्रस्य, 10 वर्षानन्तरम् एषः छात्रः कीदृशः स्यात् इति किमपि रूपं प्रथमं भवति, सः आकारः दीयते। यथा कस्यचित् कुम्भकारस्य मनसि किमपि चित्रं भवति घटस्य, तादृशः एव घटः तेन निर्मितः भवति। तथैव यदि अध्यापकस्य अन्तःकरणे यादृशं रूपं, यादृशः आकारः शिक्षानीत्याधारेण निर्मितः तस्य अन्तःकरणे न भवति चेत् आकारः आगन्तुं न शक्नोति। किञ्चित् उक्तं वर्तते,
इंडियामेव अहं वदामि कि मूर्ति की दिव्यता या भव्यता तभी है जब मूर्तिकार के हृदय में उपस्थित हो। अगर मूर्तिकार के हृदय में उपस्थित नहीं होगी और किसी को नकल करके वो मूर्ति बना रहा है, तो मूर्ति की दिव्यता और भव्यता उसमें नहीं होती। जब वो अपने हृदय से उसको निर्माण करता है, तब जाकर के उसमें दिव्यता आती है। ये दोनों का उभयो हो यदि तथा संयोगः न भवति चेत अतएव अन्तेवासित्वस्य अवधारणा अस्माकं शास्त्र परंपरायां वर्तते। पुनश्च शिक्षया चरित्र निर्माणं भवेत इति शिक्षा नीति वदति। शिक्षार्थिषु नैतिकता, तार्किकता, करुणा, संवेदनशीलता विकासं गच्छेत। पाठ्य सामग्री कीदृशी स्यात् तत्र कश्चन संकेतः अस्माभिः लभ्यते। पुनश्च तत्रैव शिक्षा नीतिः द्वितीयं पक्षमपि स्वीकरोति यत् साथ ही रोजगार के लिए सक्षम बनाया जाना चाहिए। तस्यां करुणापि स्यात्, तस्यां संवेदनशीलतापि स्यात्। यतो हि एतद् उच्यते कीदृशः वैज्ञानिकेपि यः किञ्चित् तादृशं रूपं ददाति यद् विध्वंसकं तादृशं किमपि लक्ष्यते। तत्रापि यदि वैज्ञानिके कदाचित् करुणा, कदाचित् संवेदनशीलता वर्तते चेत् तर्हि तेन निर्मिते उपकरणे सत्यपि सः वैज्ञानिकः निश्चित रूपेण प्रयतिष्यते यत् एतस्य दुरुपयोगः न भवेत्। चिन्तयतु, यदि कश्चन वैज्ञानिकः यः एतादृशम् उपकरणं निर्माति, सः तस्य विध्वंसम् अपि कर्तुं शक्नोति। तस्य हस्ते सर्वं वर्तते, सः किं किं न कर्तुं शक्नोति। अतः संवेदनशीलता स्यात्, करुणा स्यात्, तार्किकता स्यात्, नैतिकता स्यात्। तथैव छात्रेषु अपि एतादृशः सर्वेपि गुणाः आगच्छेयुः इति शिक्षानीतिः वदति। पुनश्च मुख्यां वार्तां करोति अहम् अन्तिमम् उपान्तिमं शिक्षानीतिः आगत्य पुनः अग्रे किंचित संक्षेपेण वदिष्यामि। यह राष्ट्रीय शिक्षा नीति भारत की परंपरा और सांस्कृतिक मूल्यों के आधार को बरकरार रखते हुए, अर्थात भारतस्य परंपरा लुप्ता न भवेत्, ह्रासं न गच्छेत्, एवं सांस्कृतिक मूल्यानि अपि लुप्तानि न स्युः, तत् तिष्ठेयुः एव। 21वीं सदी की शिक्षा के लिए आकांक्षित जो लक्ष्य हैं, उनके संयोजन में शिक्षा व्यवस्था सुधार का और पुनर्गठन का प्रस्ताव रखती है। किनमें? सभी से क्या अर्थ होगा? सामाजिक भी होगा, आर्थिक भी होगा, भौतिक भी होगा। आप जब विवेकानंद जी के शिक्षा के लक्ष्य को लेते हैं, जो शिक्षा क्या है, तो वो कहते हैं कि व्यक्ति के अंतर्गत जितने भी शक्तियां हैं, उन सभी अंतर्निहित शक्तियों का विकास करना है। तो उसका अर्थ यही होता है कि व्यक्ति के जितने आयाम हैं, व्यक्ति जो है, वो जो दिख रहा है, उस सबको, उसका जो अंदर है, उनको बाहर प्रकाशित करना है। तो क्या क्या है उसके अंदर? तो यही सब उसके अंदर पक्ष हैं। उसका एक आध्यात्मिक पक्ष भी होगा, उसका एक आर्थिक भी होगा, भौतिक भी होगा, इस प्रकार सामूहिक भी होगा। उन सब का विकास करना शिक्षा है। किसी एकमात्र रोजगार के लिए मात्र तैयार करना शिक्षा नहीं हो सकती। यदि भारतस्य परंपरा और सांस्कृतिक मूल्यानि यथावत् स्युः एवं विश्वस्मिन् विश्वे अपि अस्माकं स्थितिः उपरि स्यात्, तर्हि अस्माभिः चिन्तनीयं संस्कृत शिक्षा एवं शास्त्रीय अस्माकं शिक्षा किं द्वयं पूरयितुं शक्नोति वा? एवं संस्कृत शिक्षा शिक्षक शिक्षायां या पाठ्यक्रमः वर्तते, अध्यापकाः एव सज्जीकरणीयाः खलु। अध्यापकाः एव सर्वं पाठयिष्यन्ति। अध्यापकानां सज्जीकरणमेव संस्कृत शिक्षक शिक्षायाम् एवं विश्वविद्यालयस्य शिक्षायां प्रमुखं लक्ष्यं केवलं पाठनं न भवति, अध्यापकस्य सज्जीकरणमेव प्रमुखम् एवं अनुसन्धानः विकासश्चैव प्रमुखं वर्तते। अतः किम् अस्माकं शास्त्रीय शिक्षायाम् एवं संस्कृत शिक्षायाम् एतादृशाः विषयाः सन्ति, ये उभयत्र अधुनैव अस्माभिः चिन्तनीयं। यतो हि एषा शिक्षानीतिः वदति, परिष्कारं करोति संस्कृतस्यापि ये याः शिक्षा संस्थाः वर्तन्ते, कालक्रमेण तासामपि शिक्षा संस्थानां
बहु विषयक शिक्षा संस्थासु परिवर्तनं परिणमनं भविष्यत्येव। अतः अधुना आरभ्य एव अस्माभिः सर्वैः संस्कृत शिक्षाविद्भिः एतत् अवलोकनीयम्, एतं चिन्तनीयं भवेत् यत् अस्माकं शिक्षा केवलं सांस्कृतिकीं परम्पराम् एवं भारतीय मूल्यानि भारतीय परम्परां संरक्षितुं तु प्रयत्नं कुर्यादेव, परन्तु विश्वस्मिन् यः विकासः जायमानः विश्वे वर्तते तत्र अस्माकं स्थितिः सुदृढा स्यात्। जगद्गुरुः अहम भारत देशो अपि स्यात्, न केवलं भारतीय परंपरायां सांस्कृतिक मूल्येषु अपितु आजीविकायाम् अपि स्यात्। तादृशी स्थितिः कथम् आगन्तुं शक्नोति अस्माकं संस्कृत छात्राणां कृते। अयम् अधुना अवलोकयामः, महद् अन्तरालम् अवलोक्यते सामान्य शिक्षायां एवं संस्कृत शिक्षायां, तत्रापि कर्तुं प्रयत्नः करणीयः। चतुर्थे पृष्ठे किञ्चित् लिखितमस्ति संस्कृत विषये। तत् किञ्चित् उक्त्वा संस्कृत शिक्षया अथवा संस्कृत शिक्षा किं कर्तुं शक्यते इति। प्राचीन और सनातन भारतीय ज्ञान और विचार की समृद्ध परंपरा के आलोक में यह नीति तैयार की गई है। ज्ञान, प्रज्ञा और सत्य की खोज को भारतीय विचार परंपरा और दर्शन में सदा सर्वोच्च मानवीय लक्ष्य माना जाता था। प्राचीन भारत में शिक्षा का लक्ष्य सांसारिक जीवन अथवा स्कूल के बाद के जीवन की तैयारी के रूप में ज्ञान अर्जन नहीं बल्कि पूर्ण आत्मज्ञान और मुक्ति के रूप में माना गया था। तक्षशिला, नालंदा, विक्रमशिला और वल्लभी जैसे प्राचीन भारत के विश्व स्तरीय संस्थानों ने अध्ययन के विविध क्षेत्रों में शिक्षण और शोध के ऊंचे प्रतिमान स्थापित किए थे और विभिन्न पृष्ठभूमि और देशों से आने वाले विद्यार्थियों और विद्वानों को लाभान्वित किया था। इसी शिक्षा व्यवस्था ने चरक, सुश्रुत, आर्यभट्ट, वराहमिहिर, भास्कराचार्य, ब्रह्मगुप्त, चाणक्य, चक्रपाणी, दत्ता, माधव, पाणिनि, पतंजलि, नागार्जुन, गौतम, पिंगला, शंकरदेव, मैत्रेयी, गार्गी और थिरुवल्लुवर जैसे अनेक महान विद्वानों को जन्म दिया। इन विद्वानों ने वैश्विक स्तर पर ज्ञान के विविध क्षेत्रों जैसे गणित, खगोल विज्ञान, धातु विज्ञान, चिकित्सा विज्ञान और शल्य चिकित्सा, सिविल इंजीनियरिंग, भवन निर्माण, नौकायान निर्माण और दिशा ज्ञान, योग, ललित कला, शतरंज इत्यादि में प्रामाणिक रूप से मौलिक योगदान दिए। भारतीय संस्कृति और दर्शन का विश्व में बड़ा प्रभाव रहा है। वैश्विक महत्व की समृद्ध विरासत को आने वाली पीढ़ियों के लिए न सिर्फ सहेज कर संरक्षित करने की जरूरत है बल्कि हमारी शिक्षा व्यवस्था द्वारा उस पर शोध कार्य होने चाहिए, उसे और समृद्ध किया जाना चाहिए और नए नए उपयोग भी सोचे जाने चाहिए। वयं कस्याः अपि शिक्षाः नीतेः इतः किम अधिकम अपेक्षितुं शक्नुमः। अधुना यथा उच्यते नौ बाल इज इन आवर कोर्ट। अधुना दायित्वम् अस्माकं जातं। भवतां ध्वनिः न आयाति आचार्याः। सत्यं। तर्हि अधुना शिक्षायाम् अद्यावधि कदापि कापि पाठ्यचर्या रूपरेखा अस्माभिः न रचिता। कीदृशी पाठ्यक्रम रूपरेखा स्यात् इति अत्र लिखितं वर्तते। एतम् आधारं स्वीकृत्य यदि वयं चलामः एकाम् उत्तमां रूपरेखां वयं स्थापयितुं शक्नुमः इति। अधुना किञ्चित् चलामः। कीदृशी शिक्षक शिक्षा उक्ता वर्तते अधिकं न वदामः। प्रायः वयं जानीमः, बहु सत्राणि अस्माभिः स्वीकृतानि वर्तन्ते। एकं लिखितं वर्तते यत् समेकित पाठ्यक्रमः भविष्यति, चतुर्वर्षीयः पाठ्यक्रमः भविष्यति। पूर्वमपि आसीत्, अधुना किम् अन्तरं वर्तते? तत्र लिखितमस्ति यत् ड्युअल् मोड् भविष्यति। ड्युअल् मोड् इत्युक्ते बीएड डिग्री तो भविष्यति एव, परन्तु तेन उपाधिना सह कस्यापि भाषायाः, कस्यापि साहित्यस्य, विज्ञानस्य वयं जानीमः
वयं स्वीकृतं शक्नुमः। अतः ड्युअल डिग्री इति भवति। इत्युक्ते बीए अपि वर्तते, स्नातक शिक्षा अपि वर्तते, पुनश्च बीएड शिक्षा अपि वर्तते। द्वयोः अस्ति चेत् कथं संगमः जायेत? बहुत्र तैः लिखितमस्ति। वयं संस्कृत सामान्य शिक्षायां यत्र यत्र संस्कृतं वर्तते, संस्कृत विभागाः सन्ति, तत्र अहं न गच्छामि, यतोहि तत्र उक्तं वर्तते यत् तादृशाः शिक्षा विभागाः विशेष रूपेण तासु संस्थासु कल्पिता भवेयुः। ये स्टैंड अलोन वर्तन्ते, यत्र केवलम् एकस्य विषयस्य चलति, परन्तु यदा सर्वे विषयाः भविष्यन्ति, शिक्षाशास्त्रस्यापि सर्वत्र विषयः स्यात्, एवं तस्यां संस्थायां मनोविज्ञानस्य, दर्शनशास्त्रस्य, विज्ञानस्य, गणितस्य ये केऽपि विभागाः सन्ति, तेषां ये योग्याः विशेषज्ञाः वर्तन्ते, ततः सहयोगः स्वीकरणीयः। परन्तु संस्कृत संस्थासु तु तादृशाः विभागाः न भवन्ति एव। अतः तादृशे पाठ्यक्रमे संस्कृत शिक्षा संस्थासु विश्वविद्यालयेषु कथं तेषां विषयाणां सहकारः अस्माभिः स्वीकर्तुं शक्यते इति कश्चन चिन्तनीयः विषयः अस्माकं कृते स्यात्। परन्तु यत्र अहं किञ्चित् लक्षितुम् इच्छामि, वस्तुतः एतदपि उक्तं वर्तते, यदि कश्चन स्नातको परीक्षानन्तरं, स्नातकोपाधि प्राप्तेनन्तरं शिक्षा जगति प्रवेष्टुम् इच्छति, सोऽपि वर्षद्वयस्य शिक्षाशास्त्री बीएड वा परीक्षां कर्तुं शक्नोति। तदर्थमपि पाठ्यक्रमः स्यात्। यदि चतुर्वर्षीय स्नातक कक्षाम् उत्तीर्य वा अथवा स्नातकोत्तर कक्षाम् उत्तीर्य यदि इच्छति प्रवेष्टुं, तर्हि तस्य कृते अपि एकवर्षीयः पाठ्यक्रमः स्यात्। एतत् सर्वम् अस्माकं कृते अपि भविष्यति। तत्र अहं न गच्छामि। अहं केवलं संस्कृत शिक्षायाः, इत्युक्ते संस्कृत संस्थासु यत्र लिखितं वर्तते तत्र अहं किञ्चित् दृष्टिपातं करोमि एवं भवताम् अपि अवधानम् इच्छामि। तदेव उक्त्वा अहं संक्षिपामि। तत्रैव अस्माभिः चर्चा करणीया, यतोहि यदि अस्माकं समक्षं गत अग्रिमवर्षे सामान्य शिक्षायाः कृते अध्यापक शिक्षायाः रूपरेखा गच्छति चेत् संस्कृत शिक्षायाः संस्कृत संस्थासु रूपरेखां कः निर्माणं करिष्यति, तद् अस्माकं दायित्वं वर्तते। तथा अस्माभिः स्वयमेव इतः आरभ्य तादृशः प्रयत्नः अस्माभिः करणीयः वर्तते। 22 बिन्दुः वर्तते, तत्र नवमः अस्ति 22.9। अहं केवलं पठामि, भवन्तः सर्वेपि अनुभविनः ज्ञास्यन्ति एव। उच्चतर शिक्षा एवं उससे आगे की शिक्षा के साथ कदम से कदम मिलाते हुए बाद में उल्लिखित प्रमुख पहलों को संभव बनाने के लिए आगे भी कई कदम उठाए जाएंगे। पहला, ऊपर उल्लिखित सभी कोर्स को, वही 3 जो कोर्स हैं और जो भी सभी शिक्षाओं के लिए एमएड में और एमए वगैरह में जो रखे गए, विकसित करना एवं उनका शिक्षण शिक्षकों एवं संकाय की उत्कृष्ट टीम का विकास करना होगा। भारतीय भाषाओं, तुलनात्मक साहित्य, सृजनात्मक लेखन, कला, संगीत, दर्शन शास्त्र आदि के सशक्त विभागों एवं कार्यक्रमों को देश भर में शुरू किया जाएगा और उन्हें विकसित किया जाएगा। साथ ही इन विषयों में दोहरी डिग्री 4 वर्षीय बीएड से डिग्री कोर्स विकसित किए जाएंगे। ये विभाग एवं कार्यक्रम विशेष रूप से उच्चतर योग्यता के भाषा शिक्षकों के एक बड़े कैडर को विकसित करने में मदद करेगा। साथ ही साथ कला, संगीत, दर्शन शास्त्र एवं लेखन के शिक्षकों को भी तैयार करेगा, जिनकी देश भर में इस नीति को क्रियान्वित करने हेतु तुरंत आवश्यकता होगी। और इसके बाद जिस पॉइंट को अंतिम में मैं लेना चाहता हूं वो है जो 22.15, जो हमारे लिए अस्माकं कृते चिन्तनीयं वर्तते और यत्रम इच्छामि स्वतंत्रतया किंचित अस्माभिः संगोष्ठी इत्यादि अथवा कार्यशाला अस्माभिः करणीया। संस्कृत भाषा के बृहद एवं महत्वपूर्ण योगदान तथा विभिन्न विधाओं एवं विषयों के साहित्य, सांस्कृतिक महत्व, वैज्ञानिक प्रगति के चलते संस्कृत को केवल संस्कृत पाठशालाओं एवं विश्वविद्यालयों तक सीमित न रखते हुए इसे मुख्य धारा में लाया जाएगा। स्कूलों में त्रिभाषा फार्मूला के तहत एक विकल्प के रूप में, साथ ही साथ उच्चतर शिक्षा में इसे पृथक रूप से नहीं पढ़ाया जाएगा, बल्कि एवं नवाचारी तरीकों से
एवं अन्य समकालीन विषयों के साथ जोड़ा जाएगा। अतः इस नीति के बाकी हिस्से से संगतता रखते हुए, जिसका मैंने संकेत किया पहले, वे संस्कृत विभाग जो संस्कृत एवं संस्कृत ज्ञान व्यवस्था के शिक्षण एवं उत्कृष्ट अंतर्विषयी अनुसंधान का संचालन करते हैं, उन्हें संपूर्ण नवीन बहुविषयी उच्चतर शिक्षा व्यवस्था के भी मजबूत किया जाएगा। यदि छात्र चाहें तो संस्कृत उच्चतर शिक्षा का स्वाभाविक हिस्सा बन जाएगा। शिक्षा एवं संस्कृत विषयों में 4 वर्षीय बहुविषयक बीएड डिग्री के द्वारा मिशन मोड में पूरे देश के संस्कृत शिक्षकों को बड़ी संख्या में व्यावसायिक शिक्षा प्रदान की जाएगी। शास्त्रीय भाषा के संस्थान अपनी स्वायत्तता को बरकरार रखते हुए विश्वविद्यालयों के साथ संबद्ध होने या उनमें विलय का प्रयास करें, ताकि एक सुदृढ़ एवं गहन बहुविषयी कार्यक्रम के हिस्से के तौर पर संकाय कार्यक्रम कर सके एवं छात्र प्रशिक्षण प्राप्त कर सके। अत्र शिक्षा नीति बदति संस्कृत शिक्षायाः संस्थाः यदि इच्छन्ति ते ड्युअल मोड मध्ये किंचित शिक्षा शास्त्रस्य पाठ्यक्रमान् स्व उद्देश्यानुसारं कल्पितुं शक्नुवन्ति। तत्र अस्माभिः अवश्यं प्रयत्नः करणीयः यत् सामान्य शिक्षायाः एवं सामाजिक लक्ष्यानि एवं राष्ट्रीय लक्ष्यानि सर्वाणि अपि पूरयितुम् अस्माकं पारम्परिकः छात्रः कथं योगदानं कर्तुं शक्नोति तादृशं कमपि पाठ्यक्रमस्य निर्माणं वयं करिष्यामः। तादृशी रूपरेखायाः विषये अवश्यमेव चिन्तनीयम्। अग्रे कदापि एतादृशः कार्यक्रमः भवति चेत् अथवा केन्द्रीय संस्कृत विश्वविद्यालय पक्षतः भविष्यति चेत् पुनः वयं नूतनैः बिन्दुभिः आगमिष्यामः। एतदेव उक्त्वा अहं विरमामि एवं आयोजकैः अहम् अत्र आहूतः किञ्चित् वक्तुं कथयितुं तेषां सर्वेषां कारुण्यम् उक्त्वा अहं विरमामि। धन्यवादः। अस्तु, अनुगृहीतः वयम् आचार्याणां शिक्षा संकायस्य संकाय प्रमुखाणाम् उद्बोधनेन अधुना साक्षात् वयम् अग्रिम सत्रं प्रति प्रविशामः। अग्रिम सत्रस्य उद्बोधकाः सन्ति केन्द्रीय संस्कृत विश्वविद्यालयस्य जम्मू परिसरस्य निदेशकाः श्रीमन्तः मदन मोहन झा महोदयः। विश्वविद्यालयस्य शिक्षाशास्त्र विभागस्य इमे आचार्याः वस्तुतः संस्कृत क्षेत्रे अनुप्रयुक्त प्रविधेः प्रथम प्रयोक्तारः सन्तीति यदि वदामः चेत् कापि अतिशयोक्तिः न भविष्यति। यतोहि वस्तुतः फेसबुक इत्यस्य प्रयोक्तारः विरलाः एव संस्कृतज्ञाः भवेयुः ये एतैः सञ्चालितेन संस्कृत भारतम् इत्यनेन फेसबुक पुटकेन परिचिताः न स्युः। न केवलं फेसबुक इत्यस्मिन्नेव अपितु एते आचार्याः विविध शब्दकोशानां संस्कृत पुस्तकानां ई संस्करणस्य ऐप इत्यस्य निर्मातारः अपि सन्ति। वस्तुतः सूचना संप्रेषण प्रविधेः अनुप्रयोगः संस्कृत शिक्षायां कथम अस्माभिः करणीयं तन्निमित्तं सम्यक् मार्गदर्शनं कुर्वन्तः सन्ति इमे आचार्याः। अद्य संस्कृत शिक्षायै राष्ट्रीय शिक्षा नीतेः परिप्रेक्ष्ये सूचना संप्रेषण प्रविधिः इत्यस्मिन् विषये एते आचार्याः अस्मान् निर्दिशन्ति। आचार्याणां स्वागतम्। श्रीमतां मदन मोहन झा वर्याणाम्। सर्वेभ्यो नमो नमः। सम्माननीयाः समायोजकाः अपि च अस्माकं गुरवः आचार्याः सुदेश कुमार शर्मा महोदयाः, सुन्दरम् आयोजनमस्ति। श्रोतारः अपि तथैव सन्ति। वस्तुतः राष्ट्रीय शिक्षा नीति विषये तु अस्माकम् आचार्याः संस्कृतस्य कथं तत्र स्थानमस्ति इति विषये बहु उक्तवन्तः।
वास्तविकता अपि अस्ति। तत्र एकं सूत्रम् उक्तवन्तः अस्माकम् आचार्यः सुरेश शर्मा महोदयः, जो भारतीय शिक्षानीतौ भारतीय संस्कृतेः स्थानं तत्र शिक्षानीतौ वर्तते एव, अस्माकं परम्परायाः स्थानमस्ति। तो अस्माकं परम्परायाः स्थानं बहूनां अत्र संगोष्ठीनाम् आयोजनं जातमस्ति भारतीय शिक्षानीतौ। तत्र सर्वत्र कुत्रचित् एवमपि चिन्तनं भवति अस्माकं अध्यापकानाम् अथवा चिन्तकानां यत् संस्कृतस्य तथा स्थानं नास्ति। परम् एवं नास्ति। संस्कृतं तु सर्वत्र अस्माकं राष्ट्रीय शिक्षानीतौ मूलभूत रूपेण अस्ति एव। यतोहि तत्र पारंपरिक भारतीय परंपरायाः संरक्षणं करणीयं, भारतीय भाषाणां तत्र संरक्षणं भवेत् इत्यादि विषयाः तु अस्माकं राष्ट्रीय शिक्षानीतौ वर्तते एव। तर्हि चिन्तनं भवति कि यत् जे अस्माकं फाउंडेशनल संस्कृत अस्ति तस्य विकासः कथं भवेत्। यतोहि फाउंडेशन यदि सम्यक् न भवति तर्हि उच्चकक्षायां सम्प्रत्यपि कष्टं तु सर्वे अनुभवन्ति एव। ये छात्राः उच्चकक्षायाम् आगच्छन्ति, फाउंडेशन तस्य प्रारंभिक स्रोतरूपेण तस्य परिवर्तनं न जातमस्ति। एतदर्थं ICT इत्यस्य उपयोगः, सूचना संप्रेषण तकनीकेः उपयोगः प्रारंभादेव यदि भविष्यति तर्हि यतोहि शैक्षिक यत् तकनीकी प्रविधि शास्त्रं यद् वर्तते, ICT यद् वर्तते, ICT इत्यस्य तात्पर्यं भवति यत् व्यावहारिक प्रशिक्षणस्य उपकरण निर्माणं अपि च सहायक उपकरणानां विकसनं, सूचना संप्रेषण तकनीकी प्रयोगार्थं बुनियादी प्रशिक्षण प्रदानं। यथा साक्षादेव अस्माकम् आचार्याः उक्तवन्तः यत्र शिक्षकानां सज्जीकरणमपि मुख्यमस्ति अस्माकं संस्कृत शिक्षायां। तत्रैव शिक्षकानां सज्जीकरणं कथं भवितुमर्हति, यदि बेसिक शिक्षायां तस्य बेसिक प्रशिक्षण व्यवस्थायां यदि तस्य प्रशिक्षणं सम्यक् भविष्यति अध्यापकानां, तर्हि ते सूचना संप्रेषण प्रविधौ यदि प्रबुद्धाः भवन्ति तर्हि ते कक्षा संचालने, संस्कृत भाषा संचालने, संस्कृत शिक्षायाः संचालने दक्षाः भवितुमर्हन्ति। एतदर्थं ये अस्माकं संस्कृत शिक्षायां यानि उद्देश्यानि सन्ति अस्माकं सूचना प्रविधेः, तत्र मुख्यं भवति सरलोपागमानाम् उपयोगार्थं पाठ्यक्रम निर्माणं, द्वितीयं भवति अभिप्रेरणं, विस्तृत सहभागिता तृतीयम्, उन्नत लेखनं चतुर्थं, शिक्षणार्थं विषयाणां सरलीकरणं मुख्य रूपेण पंचमं साधनम् अस्ति, उद्देश्यम् अस्ति। तो यदि एवं यदि चिन्तनम् अस्ति यत् विषयान् सरलीकरणम् आवश्यकम् अस्ति। सरलीकरणं सम्प्रति तु विविधेषु पाठ्यक्रमेषु सर्वेषु विद्यालयेषु ऑनलाइन टीचिंग प्रचलति एव। ऑनलाइन टीचिंग माध्यमेन ICT इत्यस्य प्रयोगः तु सर्वत्र भवति। अत्र अहम् उपस्थापयामि यत् प्रारंभिक संस्कृत शिक्षणे जे प्रारंभकाल फाउंडेशनल संस्कृत मध्ये कथम ICT इत्यस्य उपयोगः भवेत्, तत्र कारणमस्ति। अहं प्रदर्शयामि। बहु मम मते यत् अस्माकं चिन्तनमस्ति त्रिविधं साधनमस्ति। त्रिविधं साधनम् अर्थात् तंत्रांश निर्माणमस्ति। तंत्रांशानां यदि विकासः भविष्यति, निर्माणं भविष्यति, तंत्रांश माध्यमेन शिक्षणं सम्यक् भवितुमर्हति। यतोहि तत्र छात्राः प्रवीणाः अपि सन्ति, छात्राः रुचिम् अपि प्रदर्शयन्ति तंत्रांशे। अपि च पुनः भवति क्लासरूम टीचिंग यदस्ति, क्लासरूम टीचिंग मध्ये सर्वं प्रचलति, मौखिकमेव प्रचलति अधिकं। तत्र यदि ICT संचारमाध्यमस्य प्रयोगः भवेत् तर्हि शिक्षणं समुचितं भवितुमर्हति। तदपि प्रदर्शयिष्यामि। पुनश्च भवति सोशल मीडिया। अस्माकं ये संचार साधनानि यानि सन्ति तत्र सोशल मीडियायाः स्थानं बहु वर्तते अस्माकं भारते। प्रायः भारते एव
सर्वत्र सर्वाधिक फेसबुक इत्यस्य प्रयोगः भवति। सर्वेषु देशेषु भारतस्य संख्या एव सर्वाधिका वर्तते। तर्हि यदि फेसबुक माध्यमेन अन्य सोशल साइट जनसंचार माध्यमेन यदि संस्कृतस्य प्रचारः प्रसारः सर्वत्र भवितुमर्हति तर्हि तस्यापि उपयोगः करणीयः एव इति विचिन्त्य साधनत्रयम् अहं स्वीकृतवान्। अस्माकं यत् यथा उक्तवान् कि संस्कृतं भारतम् अस्ति, संस्कृतं भारतमपि सोशल साइट अस्ति। तत्र प्रायः 80,000 जनाः संस्कृत जनाः भवन्ति। ते प्रायः संस्कृते एव सर्वं कुर्वन्ति। तथैव ऐप् निर्माणं यदस्ति ऐप् निर्माणमपि विविध स्तरीयाणां छात्राणां कृतं वर्तते। सम्प्रति अपि ऑनलाइन टीचिंग यदा प्रचलति तत्रापि बहुनां ये संगणक ज्ञान जे वैज्ञानिनः सन्ति तेषां प्रयासेन प्रायः बहूनां संसाधनानां तन्त्रांशानां निर्माणं प्रचलति जातमस्ति। एव अस्मिन् एव क्रमेण यथा अनुशिक्षणं प्रचलति, अनुशिक्षणस्य निर्माणं जातमस्ति। अनुशिक्षण माध्यमेनापि तत्र रुचि प्रवर्धनं भवति, विषयाणां सरलीकरणं भवति। अहं प्रदर्शयामि यथा प्रारंभिक संस्कृत शिक्षणस्य आरम्भः प्रथम कक्षातः भवति। प्रथम कक्षायां किं कर्तुं शक्नुमः वयं, यतोहि तत्र तु वर्णमालायाः ज्ञानं न भवति। एवमेव यत्र सम्प्रत्यपि यस्मिन् प्रदेशे जे देवनागरी स्क्रिप्ट देवनागरी लिप्याः अभावः वर्तते, अर्थात् न प्रचलति। यथा उत्कल प्रदेशे भवतु, आंध्र प्रदेशे भवतु, तत्र यतोहि राष्ट्रीय शिक्षा नीतौ प्रादेशिक भाषायाः प्राधान्यम् अस्ति। एतदर्थं यत्र देवनागरी लिपेः अध्यापनं न भवति, तत्र प्रयोगः न भवति, तत्रत्यानां छात्राणां विशेषतः यदि वर्ण शिक्षणं वर्णमालायाः अध्यापनं शिक्षणं भवेत् तर्हि एव संस्कृतस्य विकासः तस्मिन्, अथवा तत्र यदि तस्यां भाषायां संस्कृत वर्णमालायाः प्रशिक्षणं भवेत्, प्रशिक्षणस्यापि तात्पर्यम् आवश्यकं नास्ति। तत्र केवलम् अनौपचारिक रूपेण एव यदि तस्यां कक्षायां यथा भवतु प्रथमा कक्षा भवति, प्रथमा कक्षायां अर्थात् क्लास 1 मध्ये यदि वर्णमालायाः चित्रमेव तत्र स्थापयामः तर्हि दृष्ट्वा एव, यतोहि अस्माकं शिक्षाशास्त्रेण एतत् मतं भवति, स्पष्टं भवति यत् दर्शनादेव पुनः पुनः अभ्यासमाध्यमेनैव शिक्षणं भवितुमर्हति। तर्हि तत्र यदि वर्णमालायाः फलकं निर्माय तस्यां कक्षायां संस्थापयिष्यामः तर्हि स्वतः एव वर्णमालायाः शिक्षणं भवितुमर्हति। एवमेव यदि क्रीडामाध्यमेन तेषां क्रीडामाध्यमेन शब्दार्थानां ज्ञानं भवेत्, शब्दानां ज्ञानं भवेत्, शब्दरूपाणां धातुरूपाणां कृदन्त प्रत्ययानां तद्धित प्रत्ययानां यदि ज्ञानं केवलं क्रीडा माध्यमेन भवितुमर्हति, तत् साधन निर्माणं केवलं ICT माध्यमेन भवितुमर्हति, येन छात्राः शिक्षणे स्वकीयं रुचिं प्रदर्शयन्ति, अपि च अध्यापकाः अपि अध्यापने रुचिं प्रदर्शयन्ति इति चिन्तनमस्ति। एवमेव सम्प्रति वयं अहं स्क्रीन शेयर कृत्वा प्रदर्शयामि कथं गेम इत्यस्य क्रीडा इत्यस्य निर्माणं कथं भवितुमर्हति। मम एप्लिकेशन् अपि अस्ति, तत् दृष्ट्वा प्रदर्शयामि। एवं च कथं पाठस्य निर्माणं भवितुमर्हति, कथम् अभ्यासकार्यम् ICT माध्यमेन भवितुमर्हति, एतेषां सर्वेषां प्रदर्शयिष्यामि। सम्प्रत्येव स्क्रीन शेयर कृत्वा दर्शयामि। यदि सौविध्यम् अस्ति तर्हि स्क्रीन शेयर करोतु भवान्।
स्क्रीन शेयर डिजेबल अस्ति वा? नियन्तारः निवेद्यन्ते स्क्रीन शेयर इत्यत्र तत्र प्रायः प्रथमी कक्षात् आरभ्य द्वादश कक्षा पर्यन्तं प्रायः ICT माध्यमेन कथम् अध्यापनं भवितुमर्हति, किं च तत्र संसाधनं भवितुमर्हति, कथं तस्य पाठ्यविषयाणां प्रस्तुतीकरणं भवितुमर्हति, एतत् विषये मम निर्माणम् अस्ति। तत्सर्वं प्रदर्शयिष्यामि। ऐप् मध्येपि प्राथमिककक्षायाः कृते, उच्चकक्षायाः कृते, सर्वोच्च माध्यमिक कक्षायाः कृते पृथक् रूपेण ऐप् निर्माणं कृतं वर्तते। तस्य प्रयोगः अपि अति सरलः वर्तते, यतोहि मम तन्त्रांशानां निर्माणम् एवं प्रकारेण कृतम् अस्ति, ये प्रयोक्तारः भवन्ति ते सामान्य प्रदर्शनेनैव उपयोगे क्षमाः भवितुमर्हन्ति। तत्र न कोऽपि यतोहि स्क्रीन शेयर ऑप्शन नास्ति वा? डिजेबल अस्ति। अत्र केऽपि नियन्त्रकाः सन्ति न वा? आं सद्यः क्रियते आचार्य। करोतु। अरे अत्र पाठ्यांशानां निर्माणं, यतोहि विषयाणां सरलीकरणम् आवश्यकं भवति। धातुरूप शब्दरूप माध्यमेन शब्दरूपाणां धातुरूपाणां कंठस्थीकरणस्य यद्यपि अस्माकं संस्कृते महत्वपूर्णम् अस्ति कंठस्थीकरणं, तथापि सौविध्य दृष्ट्या साक्षादेव शब्दरूपाणां कथं प्राप्तिः भवितुमर्हति, कथं च धातुरूपाणां प्राप्तिः भवितुमर्हति, शब्दार्थानां कथं चयनं भवितुमर्हति, शब्दार्थानां ज्ञानं कथं भवितुमर्हति, जे शिशवः भवन्ति, बालकाः भवन्ति, तेषां रुचिवर्धनं कथं भवितुमर्हति, एतत् विषये साक्षात् एव प्रदर्शनं कृत्वा प्रदर्शयिष्यामि। अस्माकम् ऐप् अस्ति, अपि च निर्माणं यदस्ति फलक निर्माणमस्ति। सर इदानीं कर्तुं शक्यते स्क्रीन् शेर्। अत्र दृश्यते वा? अत्र पश्यतु, एते तन्त्रांशाः सन्ति, मम निर्माणमेव अस्ति। यथा दृश्यते सर। दृश्यते न वा? दृश्यते सर, दृश्यते। साक्षादेव एकम् उच्चकक्षायाः कृते यत् विश्वविद्यालये शिक्षायाः कृते यथा उक्तवन्तः, जो संस्कृतं भारतं मध्ये बहु व्याख्यानं प्रचलति, तस्य एक ऐप् अस्ति, एकम् ऐप् प्रदर्शयिष्यामि। यत् पश्यतु, अत्र जे व्याख्यातारः सन्ति, व्याख्यातॄणां केवलं नाम्ना एव तत्र यत् पुस्तकम् अध्यापनीयम् अस्ति, अध्ययनम् अस्ति, पश्यतु। अर्थसंग्रहः अनेन पाठितं, काव्यप्रकाशः, छन्दपरिचयः, यत् किमपि द्रष्टुम् इच्छति भवान्, यत् ज्योतिषम् अस्ति, तर्कभाषा अस्ति, पश्यतु। तत् तर्कभाषा पार्ट 1 पार्ट 2 एवं कृतं वर्तते। यस्य क्लिक करोतु, क्लिक करणेन साक्षात् तस्य सर्वेषां व्याख्यानम् अत्र संरक्षितम् अस्ति। यस्मिन् विषये अध्यापनं करणीयम् अस्ति तस्य व्याख्यानं शृणोतु। देशस्थाः ये विद्वांसः सन्ति, प्रसिद्धाः, तेषां सर्वेषां व्याख्यानम् अत्र सुरक्षितं संरक्षितं वर्तते। ते साक्षात् अत्र व्याख्यानं श्रोतुं शक्नुवन्ति। सर्वे अस्माकं ये प्रयोक्तारः सन्ति अस्य तन्त्रांशस्य। नेटवर्क इति बाधा वर्तते सामान्यरूपेण, एतदर्थं वीडियो न प्रचलति। एतत् अस्ति अस्माकं शास्त्रशिक्षणम् इति ऐप् अस्ति। बालकानां प्रदर्शयिष्यामि, ये लघुबालकाः सन्ति,
अस्माकं ये लघुबालकाः एतत् अस्ति संस्कृत हिंदी चित्रकोशः वर्तते। बालकानां गेम् माध्यमेन क्रीडा माध्यमेन बालकाः शब्दार्थम् अवगच्छन्ति बालकाः। एतत्तु भवति केवलं यत् विजुअल डिक्शनरी अस्ति। विजुअल डिक्शनरी यत् हिंदी भाषायाम् अस्ति, संस्कृत भाषायाम् अस्ति, तत्र चित्रम् अस्ति। एवं प्रकारेण सर्वेषां शब्दानां प्रायः प्रयोगे ये शब्दाः भवन्ति, तेषां चित्रं संस्कृत शब्दाः हिंदी शब्दाः अत्र प्राप्नो सर्च माध्यमेन अपि। एवमेव संस्कृत स्वयं शिक्षक वर्तते। सर्वेषां कृते प्रायः जे संस्कृत जे बालकाः भवन्ति अथवा जे संस्कृत टु हिंदी अत्र पाठः अस्ति। पाठेषु यत् किमपि स्वीकरोतु भवान्, बहवः पाठाः सन्ति। यथा अस्य उद्घाटनं कृतवान्, पश्यतु। जम्मू कश्मीरे नेट प्रॉब्लम प्रायः भवति, तथापि यतोहि एते तन्त्रांशानां कृते एतेषां कृते मोबाइल एव एंड्रॉइड एप्लिकेशन भवति। एंड्रॉइड मोबाइल मध्ये प्रचलति। तथापि पश्यतु, इंग्लिश आंग्ल भाषायां लेट टू बी सो बी इट अस्य संस्कृत अनुवादः किं भवितुमर्हति। अत्र चतुर्षु शब्देषु चयनं करणीयमस्ति। यथा तथैव इति तत् स्वीकृतवान्। अस्तु तथैव अस्तु इत्येव। यदि अस्य पुनः भवति आई नो इट, एतदर्थं शब्दः अस्ति वा समीचीना जानामि भोः। किम् अत्र किं भवितुमर्हति। जानामि वा इति दत्तवान्, तत्र न स्वीकरोति वा। समीचीना इति दत्तवान्, तत्रापि न स्वीकरोति। भोः इति जातं, जानामि भोः। यदि उत्तरं प्राप्तवान्, अनुवादः सञ्जातः, तर्हि जानामि भोः इति ग्रीन् भवति, ग्रीन् कलर मध्ये भवति। पुनः अत्र ऑप्शन आगच्छति अग्रिमे गच्छतु। पुनः अथवा एवमेव एतत्तु आङ्ग्लभाषायाम् अस्ति। आङ्ग्ल टु पुनः हिंदी भाषायामपि एवमेव अस्ति। संस्कृत टु हिंदी। यथा पश्यतु, एवं अस्ति संस्कृत हिंदी वाक्यम अस्ति। अरे शीला, अरे तुम्हारा तो दर्शन ही दुर्लभ हो गया, कहाँ गई थी। एतत् वाक्यम अस्ति। अत्र बहवः शब्दाः सन्ति। शब्दानां चयनं करणीयं गेम रूपेण। यदि शुद्धम् अस्ति, अस्य वाक्यस्य कृते उपयुक्तमस्ति, तर्हि तत्रैव स्थितिः भविष्यति। न चेत् पश्यतु, न तत्र स्थानं प्राप्नोति। अस्ति जरूर आवश्यकता नास्ति। कुत्र इति स्वीकृतम्। आसन् न गच्छति। भो कुत्र किं गतवती। वस्तूनि न गच्छति। तत्र केवलं क्लिक करोतु। यदा पूर्णं भविष्यति अनुवाद कार्यं, तर्हि ग्रीन् भवति। ओ शीले किं भोः दर्शनमेव दुर्लभं, कुत्र गतवती आसीत्, एवं प्रचलति।
एवं प्रकारेण अत्र प्रायः सार्धद्विसहस्र वाक्यानां सङ्कलनमस्ति। तेषां माध्यमेन प्रायः एते एवं कर्तुं शक्नुवन्ति। एवमेव अमरकोश नामकं यत् भवन्तः जानन्ति एव, अमरकोश ग्रन्थे शब्दकोश रूपेण अमरकोश तन्त्रांश निर्माणं कृतवान्। तत्रापि प्रायः सर्वे शब्दाः सन्ति, वाचस्पत्यम् अस्ति। एवमेव शब्दरूपाणां कृते अथवा संभाषण शब्दकोशः वर्तते। संभाषण शब्दकोशे तु बहु विषयाः सन्ति, विषयाणां तत्र समावेशः कृतः वर्तते। तत्र पश्यन्तु, बन्धुबान्धवानां नामानि, शरीराङ्गानाम्, एतानि सर्वाणि अत्र सन्ति। न केवलं वस्तूनाम्, अपि तु अत्र विलोम शब्दाः, अनेकार्थक शब्दाः, पर्यायवाची शब्दाः सरलमस्ति। व्यावहारिक धातु संग्रह पश्यतु। अत्र सर्वेषां धातूनां प्रायः व्यवहारे ये धातवः आगच्छन्ति तेषां सङ्कलनमस्ति। यथा अभ्यासकरणा, अभि अस अभ्यसति एवं भवितुमर्हति। एवमेव अन्येषामपि विविध आङ्ग्लशब्दानामपि सङ्कलनमस्ति, यस्य प्रयोगः संस्कृतभाषायां, देवनागरी भाषायां, हिंदी भाषायां भवति। तेषामपि आङ्ग्लशब्दानां, जैसा एकेडमी, अक्स करने का कागज, अपॉइंटमेंट, अस्य संस्कृत हिंदी भाषायाम् अपॉइंटमेंट इति प्रचलति। अस्य संस्कृत किं भवितुमर्हति, अस्य अस्ति। एवं प्रकारेण विद्यालयीय छात्राणां कृते महद् उपयोगी अस्ति। अस्य प्रयोगं प्रायः भवति। प्रायः ये ऐप् अस्ति, तन्त्रांश अस्ति, प्रायः अस्य हिंदी टु संस्कृत ऐप् एप्लिकेशन् अस्ति। प्रायः 10 लाख जनाः तस्य प्रयोक्तारः, उपयोक्तारः सन्ति। एवं प्रकारेण शब्दकल्पद्रुमं, वाचस्पत्यम् इत्यादीनाम् अपि अस्ति। केवलं संस्कृत भाषा दक्षता एक टेस्ट पेपर अस्ति। संस्कृत भाषायाः दक्षता अस्ति न वा अस्माकं, तस्य परीक्षणं साक्षात् भवति अनेन ऐप् माध्यमेन। यथा पश्यतु, अत्र एते शब्दाः प्रश्नोत्तरी अस्ति। प्रश्नोत्तरी प्रश्नानां तत्र वैकल्पिकम् उत्तरं दत्तमस्ति। तत्र केवलं क्लिक् करणीयमस्ति। इजी, मीडियम, एडवांस मोड माध्यमेन श्रृंगार मृत शीतगुः कः नेस्धीय चरिते नेक्स्ट भवितुमर्हति। मध्यम व्यायोगे मध्यम शब्दः कस्य बोधकः। यत् किमपि उत्तरमस्ति, छात्राः चयनं करोतु। यत् कृतम् अर्जुनस्य आन्सर् शुद्धं नास्ति, भीमस्य इति शुद्धं ग्रीन कलर मध्ये जातम्। एवं प्रकारेण अन्तिमे किं भवति पश्यतु। अन्तिमे आगच्छति कुल सही जवाब, कुल गलत जवाब, अनुत्तरितः प्रश्नः। एतत् सर्वम् ICT अस्ति, यत् छात्राः स्वयं तस्य ई लर्निंग मटेरियल अस्ति। ई लर्निंग माध्यमेन अस्य अनेन माध्यमेन ई लर्निंग साधनेन अध्यापनं भवितुमर्हति। एवमेव बहुनां प्रदर्शनं न करिष्यामि, मध्ये अग्रे गच्छामः। तत्र प्रदर्शयिष्यामि जो वर्णमाला अस्ति। वर्णमालायाः निर्माणम् एवं कृत्वा, यत् संस्कृत वर्णमाला वर्तते, एतत् कृत्वा एवं कृत्वा यदि छात्राणां ये प्रारंभिक कक्षायां सन्ति छात्राः, तेषां छात्राणां कृते यदि तस्यां कक्षायां तत्र केवलं फ्लैक्स माध्यमेन स्थापयिष्यामः, तर्हि वारं दृष्ट्वा एव छात्राः एतत् शिक्षणं छात्राणां कृते भवितुमर्हति। पश्यतु, सर्वेषां वर्णानां कृतं वर्तते। प्रायः विद्यालयेषु अस्य मुद्रणमपि जातमस्ति। प्रायः बहुषु विद्यालयेषु प्रचलति। तत्र कक्षायाम् अस्य संस्थापनमपि जातमस्ति। एवं प्रकारेण अस्य निर्माणं कृत्वा यत् एतदेव भवति सूचना सम्प्रेषण अस्माकं पार्श्वे यदस्ति
तस्य संप्रेषणं छात्रेभ्यः यदा क्रियते येन माध्यमेन क्रियते तदेव माध्यमरूपेण तु सूचना संप्रेषण प्रविधि वर्तते। एवं प्रकारेण अन्यदपि प्रदर्शयिष्यामि। पश्यतु, इदम् एक अभ्यास कार्यमस्ति। अस्मिन् अभ्यासकार्ये एतत् सर्वं केवलं पावर पॉइंट माध्यमेन निर्माणं जातमस्ति। पश्यतु, केवलं क्लिक् करिष्यामः, एकः शब्दः आगच्छति, अस्य शब्दस्य चित्रं किमस्ति तस्य चयनं छात्राः एव करोतु, ये बालकाः भवन्ति। यदि चित्रं समुचितम् अस्ति, चयनं जातं, न चेत् पुनः क्लिक् करोतु, तत् चित्रम् अत्र आगच्छति। एवं प्रकारेण एवं निर्माणं कृत्वा यदि छात्राणां समक्षे समुपस्थापयिष्यामः, अस्माकम् अध्यापकाः समुपस्थापयन्ति, तर्हि छात्राणां रुचिवर्धनं तु भविष्यति एव। एवमेव पश्यतु, किमपि नास्ति, क्लिक् करिष्यामः, एकं चित्रम् आगच्छति, चित्रं पृच्छतु किमिदं, कस्य चित्रमिदं। छात्राः यदि चिन्तनं कृत्वा अथ कथयति चेत् सम्यक्, न कथयति पुनः क्लिक् करोतु। अस्य हिंदी भाषायां कः अर्थः किं भवति, संस्कृत भाषायां किं भवति, एतत् आगच्छति। एवं प्रकारेण पुनः गच्छति, पुनः क्लिक् करोतु, चित्रम् आगतवान्, शब्दः अपि अर्थः अपि पुनः गच्छति। तो एवं निर्माणं कृत्वा यदि बालकेभ्यः दीयते तर्हि संस्कृत शिक्षणं सरलं भवितुमर्हति। विषये यत् काठिन्यं केवलं काठिन्य प्रदर्शनं भवति, कठिनं वर्तते संस्कृतं, तथा कठिनं नास्ति। केवलं प्रस्तुतीकरणं सरलं यदि भविष्यति तर्हि एवमेव। पश्यतु, एतत् क्लिक् करिष्यामः चेत् ये अस्माकं प्रत्ययाः सन्ति, कृदन्त प्रत्ययः, तत्र धातुः अर्थः क्त, क्तवतु, कृत्वा, ल्यप् इत्यादि एवम् आगच्छति। कस्मिन् प्रत्यये केषां धातूनां कथं रूपं भवितुमर्हति इति। यद्यपि धातुरूपाणां कृते कृदन्त प्रत्ययानां कृते अस्माकं मम निर्माणम् अस्ति, ऐप् माध्यमेन अपि अस्ति। शब्दरूपमाला, धातुरूपमाला, कृदन्तरूपमाला, एतेषां निर्माणं जातमस्ति। तथापि धातुरूपं यदि ये धातवः अस्माकं प्रारंभिक पाठ्यक्रमे सन्ति, तेषां निर्माणम् एवं कृत्वा पुनः तस्य प्रदर्शनं यदि भवेत् तर्हि एवं अहं चिन्तितवान् नहीं, एवं न कथयिष्यामि। एकः प्रयासः वर्तते। अयं पाठः अस्ति, एकस्मिन् वने चाण्डरवः नाम विद्यालये पाठितवान् कक्षायां। पाठनात् परं यदि छात्रेभ्यः इदं पीपीटी दीयते, छात्राः गृहं गत्वा पुनः अध्ययनं करिष्यति चेत्, तो अध्ययन समये एकस्मिन् वने एकः चाण्डरवः नाम एकः शृङ्गारः वसति स्म। वसति अत्र कः धातुः अथवा चाण्डरवः नाम किम् इति मनसि जिज्ञासा जाता। तस्मिन् समये किं केवलं चाण्डरवः इत्युपरि क्लिक् करिष्यामः। पश्यतु, चाण्डरवः एकं नाम अस्ति। एवं कृत्वा अस्यां कथायां चाण्डरवः कः इति विषये उक्तवान्। पुनः पाठ्यांशं प्रति क्लिक् करोतु, पुनः पाठ्यांशे आगतवान्। एवमेव वसति, चाहे एकस्मिन् शब्दस्य अर्थं प्रति ते चिन्तिताः, शङ्किताः, तर्हि एकस्मिन् इति क्लिक् करिष्यामः। एकः शब्दः सत्यम् एकविंशतिः पूर्णं विवरणम् अस्ति। पुनः यदि एकस्मिन् उपरि पाठ्यांशम् उपरि क्लिक् करिष्यामः तर्हि साक्षात् पाठ्यांशं प्रति, यत्र यदि बोध प्रश्नं प्रति गमिष्यामः, बोध प्रश्नं क्लिक् करोतु, साक्षात् बोध प्रश्नानाम् उपस्थापनं जातं। पुनः यदि पाठ्यांशं क्लिक् करिष्यामः तर्हि पुनः पाठ्यांशं प्रति आगतवान्। एवमेव आवृत्ति प्रश्ने यदि क्लिक् करिष्यामः, आवृत्ति प्रश्नाः, पुनः पाठ्यांशे यदि क्लिक् करिष्यामः पुनः अत्र आगतवान्।
एवं प्रकारेण यदि पाठ्यांशानां निर्माणं कृत्वा छात्रेभ्यः दीयते अथवा कक्षायां यदि एवं कृत्वा अध्यापयिष्यामः तर्हि छात्राणां मनसि संस्कृतं प्रति रुचिजागरणं तु भवति एव, भविष्यति एव, एवं विश्वासः वर्तते। एवमेव न केवलम् अस्माकमेव शिक्षाशास्त्रे प्रारंभिक कक्षायाम् अथवा माध्यमिक कक्षासु एव शास्त्र शिक्षणेपि एवं भवितुमर्हति। शास्त्र शिक्षणे पश्यतु, अत्र पारंपरिक विधिया आधुनिक विधिया प्रयोग संरचना विधि सूत्र प्रणाली अत्र शिक्षणम् अस्ति। शब्दरूप ज्ञानं, ये सूत्र ज्ञानं, प्रत्याहार ज्ञानं क्लिक करिष्यामः। अत्र पश्यतु, ये प्रत्याहार अल, अस, अच इत्यादि, यदि अल इति क्लिक करिष्यामः, पश्यतु अल अर्थात ल अत्र अस्ति, अ अत्र, सर्वम् अल प्रत्याहारे आगच्छति। पुनः गमिष्यामः। प्रत्याहार ज्ञानं प्रति एवं प्रकारेण यस्य उपरि क्लिक करिष्यामः तस्यैव उपस्थापनं भवति। एवं प्रकारेण शास्त्रीय कक्षास्वपि एवं अध्यापनं कर्तुं शक्नुमः वयं। न केवलम् एतदेव, पश्यतु ज्योतिष शिक्षायां यदा ज्योतिषं पाठयिष्यामः तर्हि तत्तु प्रदर्शयिष्यामि। अत्र छात्राणां रुचिवर्धनार्थं पश्यतु, यत् नेम स्टिकर भवति, एतत् सर्वम् ICT मध्ये आगच्छति एव। नेम स्टिकर भवति पुस्तके, पाठ्यपुस्तिकायां श्लेषयन्ति छात्राः, तत्र एवं कृत्वा यदि दास्यामः, यत्र न केवलं नेम स्टिकर अस्ति, सर्वेषु चित्रेषु अस्माकं संस्कृत सूक्तीनां स्थापनमस्ति। यथा सहसा विदधीतन क्रियाम विवेकः अस्ति, अस्य स्टिकर निर्माणं कृत्वा स्टिकर निर्माता प्रिंट कृत्वा यदि तेभ्यः दास्यामः तर्हि रुचिवर्धनं तु भविष्यति। अनायासेन अस्य सूक्तीनाम् अध्ययनं भवति, सूक्तीनां कण्ठस्थीकरणं साक्षात् भवितुमर्हति। एवं प्रकारेण यदि तस्य छात्रेषु रुचि संवर्धनं क्रियते चेत् प्राथमिक कक्षातः ये शिशवः भवन्ति, सम्प्रति तु वयम् एकं प्रयोगं कृतवान्। यदि देशे ये छात्राः सन्ति माध्यमिक कक्षा प्रथम कक्षातः 12वीं कक्षा पर्यन्तं, तेषां कृते स्वतंत्र रूपेण एकं पाठ कक्षायाः आयोजनं कृतवान्, वर्चुवल् कक्षायाः। तत्र अस्माकं प्रायः 25 अध्यापकाः सन्ति। 25 अध्यापकाः प्रति शनिवासरे रविवासरे देशे ये छात्राः सन्ति, ये पठितुम् इच्छन्ति संस्कृतं, तेषां कृते कक्षा प्रचालयन्ति अस्माकम् अध्यापकाः। अर्थात् अस्माकं विभागीयाः अथवा परिसरीयाः अध्यापकाः न सन्ति। देशे बहवः एतादृशाः अध्यापकाः सन्ति ये निःशुल्क रूपेण पाठयितुम् इच्छन्ति। केचन ते प्रायः सर्वेषु शनिवासरेषु रविवासरेषु च निश्चित समये निश्चित माध्यम रूपेण कोचिंग रूपेण कथम अध्यापनं भवितुमर्हति तत्र अध्यापयन्ति। तत्र बहवः छात्राः तत्र भागं ये शिशवः भागं गृह्णन्ति। तत्र प्रथमी कक्षातः तृतीय कक्षा पर्यन्तम् एकः वर्गः भवति, तेषाम् अध्यापनं प्रचलति। चतुर्थ कक्षायाः पृथक् वर्गः वर्तते, पंचमी कक्षायाः वर्तते, षष्ठ कक्षायाः प्रायः सप्तवर्गाणां तत्र चिन्तनमस्ति, अध्यापनं प्रचलति। एवं प्रकारेण सोशल मीडिया माध्यमेन अथवा एवं कथयतु गूगल मीट माध्यमेन तस्य अध्यापनं भवति, निःशुल्क अध्यापनं। तो एवं यदि करिष्यामः तर्हि एव ये अस्माकं ये छात्राः सन्ति, ये बालकाः सन्ति, तत्र तु पश्यामि अहं यत् जो अस्माकं शनिवासरे रविवासरे या कक्षा प्रचलति तत्र न केवलं लघुबालकाः आगच्छन्ति, अपि च तेषां ये
मातृचरणः पितृचरणः भवन्ति तेपि तत्र उपविश्य शृण्वन्ति। एवं प्रकारेण यदि बहवः प्रयासाः ICT माध्यमेन प्रयासः क्रियते चेत् तर्हि एव संस्कृतस्य फाउण्डेशनल् संस्कृत इत्यस्य विकासः भवितुमर्हति। इत्येव अद्य अस्मिन् कार्यक्रमे यद्यपि बहु कथनीयमस्ति, तथापि यत्किमपि अहं मम चिन्तनम् अस्ति, अर्थात् सोशल मीडिया माध्यमेन भवतु, क्लासरूम टीचिंग संगणक माध्यमेन भवतु, अथवा तंत्रांश निर्माणेन भवतु, एवं त्रिविधानाम् उपकरणानां त्रिविधानाम् ICT संसाधनानां यदि उपयोगं करिष्यामः वयं शिक्षणे, तर्हि यत् अस्माकं सर्वप्रथममेव जो अत्र राष्ट्रीय शिक्षा नीति या अस्ति अस्माकं सम्प्रति, तत् भारतीय राष्ट्रीय शिक्षा नीति रूपेण समागता। अस्य स्वागतं करणीयम् अस्याः नीतेः, यतोहि नीत्याम् अस्याम् अस्माकं संस्कृतस्य कृतेपि बहवः तत्र अवसराः सन्ति। यदि अस्य प्रयोगम् अवसरस्य उपयोगं करिष्यामः तर्हि निश्चित रूपेण संस्कृतस्य विकासः। चिन्तयन्तु, यदि मल्टी डिसिप्लिनरी यूनिवर्सिटी भविष्यति तर्हि अस्माकं छात्राः तत्र अन्येषु विषयेषु चॉइस बेस्ड क्रेडिट सिस्टम माध्यमेन अन्येषु विषयेषु अपि दक्षाः भवितुमर्हन्ति। अन्ये अस्माकं कल्चर विषये, संस्कृति विषये, संस्कृतेः सन्तरणं यत्र आङ्ग्लविद्यालयेषु अथवा इंजीनियरिंग मध्ये यदि ते केवलम् अध्ययनं कुर्वन्ति, यदि तेषु अस्माकं भारतीय परंपरा या वर्तते, अस्माकं भारतीय परंपरा अर्थात मनुष्यता, व्यक्तो व्यक्तित्वम्, अस्माकं यत् व्यक्तित्वम् अस्ति तत् यदि भारतीय व्यक्तित्वं भविष्यति, तत् भारतीय व्यक्तित्व निर्माणं केवलं संस्कृत भाषा माध्यमेन भवितुमर्हति। एतदर्थं प्रारम्भादेव फाउंडेशनल संस्कृतस्य विकासः करणीयः। तस्य विकासस्य फाउंडेशनल संस्कृतस्य विकासार्थं ICT एव सर्वप्रमुखं साधनमस्ति इत्युक्त्वा विरमामि। सर्वेभ्यो नमो नमः। यद्यपि समयः अद्य अस्माकं परिसरस्य कृते किमपि आसीत्, कोरोना टेस्ट आसीत् सर्वेषां कृते, तत् समये बहुकालं यापितवान्। सर्वेभ्यो नमो नमः, धन्यवादः। अनुगृहीताः वयम् आचार्याणाम् उद्बोधनेन पुनश्च सम्यक्तया प्रायोगिकं स्वरूपमपि अस्माभिः दृष्टम्। अधुना केंद्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरस्य सहाचार्यान् डॉक्टर नगेंद्र नाथ झा महोदयान् अहं निवेदयामि। ते औपचारिक धन्यवाद ज्ञापनेन आचार्याणां कृतज्ञतां समर्पये। आचार्य सर को प्रणाम कर लेता हूँ लाइव। सर सुदेश सर को प्रणाम कर लेता हूँ। गंगा तरंग रमणीय जटाकलापम गौरी निरंतर विभूषित वाम भागम वानेन विग्रह कलेन वक्त्रम वाराणसी पुरपतिम भज विश्वनाथम। सर्वप्रथम परिसर निदेशक आचार्य प्रकाश पांडे महोदयान् प्रति आभारः प्रकटयामि, यतोहि एते महोदयाः अस्य त्रिदिवसीय वेबिनारस्य अनुमति प्रदत्तवन्तः। अतः अहं निदेशक महोदयान् प्रति पुनः पौन्येन आभारः प्रकटयामि। महोदय, अस्मिन् सत्रे मुख्य वक्ता रूपेण आचार्य सुदेश शर्मा महोदयान् कृते अहम् आभारः प्रकटयामि। इमे महाभागा मुख्य वक्तृत्वेन संस्कृत शिक्षक शिक्षायां राष्ट्रीय शिक्षा नीते 2020 तमे वर्षे क्रियान्वयनम् इत्यस्मिन् विषये अधिकृत्य स्वकीयं विचारः अत्यंत सरलः सुन्दरः सहज रूपेण प्रस्तुतवन्तः। आचार्य सुदेश शर्मा महोदयाः संस्कृतं शिक्षायाः
प्रत्येकस्मिन् विषये ध्यानम् आकृष्टवन्तः। यद्यपि राष्ट्रीय शिक्षा नीति 20अधिक-2000 वर्षे उक्तम् अस्ति यत् अत्यंत प्रगत्या सह भारतीय मूल्यं भाषा ज्ञानं लोकचार परंपरया विषयेऽपि जागरूको भवेत्। अत्रैव 4.17 कूट मध्ये संस्कृत शिक्षक शिक्षायै अयम् उल्लेखः वर्तते यत् संस्कृत भारतीय संविधानस्य अष्टम सूच्यां वर्णिता एका महत्वपूर्णा आधुनिक भाषा भवत्यपि अस्याः शास्त्रीय साहित्यानि तावत् विशालाः सन्ति यत् सर्वाणि लैटिन ग्रीक साहित्यानि चापि मेलयित्वा अस्य तोलनं क्रियते चेत् संस्कृतस्य साम्यं कर्तुं न पारयन्ति। आचार्य सुदेश शर्मा महोदयान् अध्यापक शिक्षा कीदृशी भवति तस्या चर्चा बहुरूपेण कृता। पाठ्यस्य व्यवस्था, शिक्षणस्य व्यवस्था, एतानि सर्वाणि व्यवस्था स्पष्ट रूपेण प्रकटीकृतवन्तः। अतः अहम् आचार्य सुदेश शर्मा कृते पुनः पौन्येन आभारः प्रकटयामि। सत्रेऽस्मिन् द्वितीय मुखवक्तारः श्री रणवीर केंद्रीय संस्कृत विश्वविद्यालयस्य निदेशकः आचार्य मदन मोहन झा कृते धन्यवादः ज्ञापयामि। अस्य आचार्यस्य विषयः आसीत् संस्कृत शिक्षायै राष्ट्रीय शिक्षा नीति 20अधिक-2000 वर्षे परिप्रेक्ष्ये सूचना प्रेषणम् प्रविधि विषये स्वकीयं विचारः अत्यधिक रूपेण प्रस्तुतवन्तः। इमे महाभागाः ICT किं भवति, ICT माध्यमेन कथं पाठनीयं, केन प्रकारेण पाठनीयम्, अस्य व्यवस्था कीदृशी भवति, प्रथम कक्षातः द्वितीय कक्षा पर्यन्तं कीदृशी पठन पाठनं भवति, तस्य सर्वाः चर्चा महोदय कृतवन्तः। अतः अहं पुनः एकवारं श्री रणवीर केंद्रीय संस्कृत विश्वविद्यालयस्य निदेशकः आचार्य मदन मोहन झा महोदय प्रति सहृदयेन आभारः प्रकटयामि। अहम् एतेषां समेषां वरिष्ठ कनिष्ठ आचार्याणां सहाचार्याणां सहायकाचार्याणां कृते आभारी अस्मि यत् एते अस्मिन् परिसरे अन्य परिसरे वा ऑनलाइन माध्यमेन अन्य भागं गृहीतवन्तः। अतः समेषां कृते अहं धन्यवादं व्याहरामि। अहम् आभारी अस्मि स्वकीय विभागाध्यक्ष आचार्य जे भानुमूर्ति महोदयस्य ये अस्माकं शिक्षा विभागे ईदृशस्य वेबिनारस्य आयोजनं कृतः। क्रमेऽस्मिन् आभारः प्रकटयामि आचार्य नीलाभ तिवारी महोदयस्य ये नवोन्मेष विषये वेबिनारस्य प्रस्तावः आनीतवन्तः। महोदय, अन्ते अहं सर्वे समितियस्य यथा आयोजक समिति, परामर्श समिति, तकनीकी सहयोग समिति, संपर्क समिति, पंजीयन समिति, उपस्थिति एवं प्रमाण पत्र समिति समेषां प्रति धन्यवादं व्याहरामि। अन्ते अहं धन्यवादं व्याहरामि डॉक्टर अनूप कुमार पांडे वर्या कृते येन स्पष्टतया संचालनं कृतवन्तः। अतः धन्यवादं प्रदाय स्वकीयं वाणी विरमामि। धन्यवादः आचार्येभ्यः, धन्यवादाः।
अधुना संगोष्ठ्याः समन्वयकाः निवेद्यन्ते अग्रिमदिवसस्य सूचनायै। आचार्यः नीलाभ तिवारी महोदयः अग्रिमदिवसस्य हरि ओम्। कार्यक्रम श्रूयते? आं श्रूयते। जी जी जी। सर्वेषां कृते धन्यवादाः आचार्याणां कृते। श्वः त्रीणि सत्राणि वर्तन्ते। तेषु सत्रेषु प्रप्रथमं प्रातःकाले 10:30 एकं सत्रं वर्तते। तस्य सत्रस्य विषयः अस्ति राष्ट्रीय शिक्षा नीति के परिप्रेक्ष्य में संस्कृत शिक्षा हेतु आकलन। इस विषय पर प्रोफेसर रचना वर्मा मोहन श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालय से अपना अमूल्य मार्गदर्शन हमें प्रदान करेंगी। इसमें भी हमें सत्र के समय से पहले ही जुड़ जाना है। तत्पश्चात दोपहर 12 बजे द्वितीय सत्र है। इसमें राष्ट्रीय संस्कृत संस्थान के पूर्व कुलपति प्रोफेसर राधा वल्लभ त्रिपाठी जी का हमें मार्गदर्शन प्राप्त होगा। उनका विषय रहेगा राष्ट्रीय शिक्षा नीति संदर्भे समसामयिक विषयेषु शास्त्राणाम अनुप्रवेशः। इस विषय पर आदरणीय राधा वल्लभ त्रिपाठी जी का मार्गदर्शन कल 12 बजे। तत्पश्चात तृतीय और अंतिम सत्र है जिसमें 2 वक्तव्य हैं। पहला वक्तव्य प्रोफेसर वाईएस रमेश जी का, जिनका विषय उच्च शिक्षा अनुसंधाने भारतीय ज्ञान प्रणाल्याः अनुप्रवेशोपायाः। और तत्पश्चात द्वितीय वक्ता रहेंगे प्रोफेसर राधा गोविंद त्रिपाठी जी, राष्ट्रीय संस्कृत विश्वविद्यालय तिरुपति से, जिनका विषय राष्ट्रीय शिक्षा नीति है परिप्रेक्ष्य समावेशी संस्कृत शिक्षा यह रहेगा। तो आप सभी से निवेदन है कि आज ही की तरह कल भी अपनी उपस्थिति से इस राष्ट्रीय इस संगोष्ठी को सफल बनाने का कष्ट करें। सभी को धन्यवाद। कल पुनः मिलते हैं। जी जी नमस्कार। शांति मंत्र। नमस्कार नमस्कार नमस्कार। गुरुजी प्रणाम, गुरुजी प्रणाम प्रणाम। शांति मंत्र हमारे संचालक महोदय शांति मंत्र से आज के कार्यक्रम का समापन करेंगे। अनूप जी। सर्वेभ्यो नमस्कारः आचार्याः। समुद्र की लहरों से अशोक कुमार कछवाए। नमस्कार। नमस्कार झा जी नमस्कार। नमस्कार नमस्कार कसवा जी नमस्कार भाई नमस्कार। साहब को प्रणाम करता हूं। स्वीकार कीजिए। नमस्कार नमस्कार। समुद्र के लहर में लहर गए, समुद्र के लहर में हिमाचल से सभी अग्रजों को प्रणाम करता हूं। हिमाचल को, केरल सभी को प्रणाम। अत्र तिवारी जी पुरी भी तो है। ये पुरी को बोला ना सर मैंने, जगन्नाथ जी को। चलिए इस बहाने मुलाकात हो रही है और क्या। बहुत सुंदर आयोजन कर रहे हैं आप सब। हम सब सर, हम सब हम लोगों का है। साहू जी नमस्कार। नमस्ते सभी को नमस्ते। तिवारी जी लगता भूल गए हमें। अरे सर आप स्कूल के भोपाल में रहते हैं। डॉक्टर साहब नमस्ते जी। अरे नीलाभ जी, तिवारी जी नमस्कार। नीलाभ जी